Havirastojushtam Asresha yesha manoyanti chetaha Ye antariksham prathivi kshiyanti Tena sarpaso havamagamishtha ये दिवं देवे मनसंचरन्ति ये शामाश्रेशा अनुयन्ति कामं ते भ्यसर्पे भ्यो मधुमज्जुहामि उपाहुता पितरो ये मघासु मनोजवसस सुकृतस सुकृत्या तेनो नक्षत्रे हवमागमिष्ठा स्वधाभिर्यज्ञं प्रयतंजुषन्ता ये अग्निदग्धा ये अग्निदग्धा ये मल्लोकं पितरः क्षयन्ति यागश्च विद्मा यागुं उचना प्रविद्मा मघासु यज्ञगुं सुकृतं जुषन्ताम् गवां पति फल्गुने नाम सित्वं तदर्यमन वरुणमित्र चारु तन्त्वा भयगुं सनितारगुं सनीनां जीवा जीवन्तमुपसंविशेमां ये नेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अनियमा राजा जरस्तु विष्मान् फल्गुनेना वृषभो रोरवेति श्रेष्ठो देवानां भगवो भगासि तत्त्वा विदुः फल्गुनेस्तस्य वित्तात् अस्मभ्यं क्षत्रमजरगुं सुवीर्यम् गोमदश्ववदुपसन्नु देह भगो हदाता भगवित् प्रदाता भगो देवे फल्गुने राविवेशा भगस्ये तम्रसवंगमे मां यत्र देवे सधमागम्मदे मां आयातो देवस्सभितोपयातो हिरण्ययेन सुकृतारथेना वहनहस्तगुं सुभगं विद्महापसं प्रयच्छन्तं वपुरिं पुण्यमच्छ हस्तः प्रयच्छत्वमृतं वशीयः दक्षिणेन प्रतिगृह्णीम येन दातारमद्य सविता विधेया यो नो हस्ताय प्रसुवाति यज्ञम् त्वष्टा नक्षत्रमभ्येति चित्रा सुभगुं ससंयुमतिगुं रोचमानाम् निवेशयन्नमृता मर्त्यागश्च रूपाणि पिपुंसन् भुवनानि विश्वा
Varnastvashta Tadu Chitra Vichashta Tannakshatram Bhurida Astu Mahyam Tannaf Praja Viravati Gosanotu Govirno Ashvai Saranaktu Yajnyam Vimime Tvavayasvati Devanam Denukum Sudukhamana Pasporantim Indrasomam Vibhatu Kshemo Astunaham Shri Vaikuntha Viraktaya Swami Pushkarini Tate Ramaya Ramamanaya Venkateshaya Mangalam. Kaligenide naku kaivalyamu Kaligenide naku kaivalyamu Tolutane uvarike dorakanidi Kaligenide naku kaivalyamu Tolutane uvarike dorakanidi Kaligenide naku kaivalyamu Jaya Purushottama Jaya Pitambara Jaya Jaya Karuna Jalanidhi Jaya Purushottama Jaya Jaya Karuna Jalanidhi Dayaya Rangane Dharma
చంచలమైన ఆత్మలందుండనే అలవాటు చేసని ఉయ్యాల అలర చంచలమైన ఆత్మలందుండనే అలవాటు చేసని ఉయ్యాల పలుమారు ఉచ్ఛ్వాస శ్రీనివాస కండేనా
Yeah.
Oh.